नमो नमः। सुभाषित रत्नभण्डागारः एकं पुस्तकम् अस्ति, यत्र एवं कथितमस्ति। आकंठ जलमग्नोपि स्वालिहत्तेव जिह्वया। आकंठ जलमग्नोपि, यदि कंठ पर्यन्तं जलं मग्नम् अस्ति तथापि स्वा यथैव खादति तथैव खादति, तस्य भोजने तस्य भोजनस्य ग्रहणे परिवर्तनं न दृश्यते। अर्थात् यदा सः खादति तदा जिह्वायाः संचालनं करोति, जिह्वया लेहनं करोति, तथैव करोति। जलमग्नः वर्तते, नास्ति चिन्ता, परन्तु तस्य भोजनं यथैव विना जलं भवति तथैव जलेन सह भवति, भोजने तस्य परिवर्तनं न भवति इति कथनस्य आशयः। अर्थात् या यस्य प्रकृतिः स्वभावजनिता केनापि न त्याज्यते, यस्य प्रकृतिः स्वभावजनिता, यस्य प्रकृति स्वभावजनिता अस्ति, प्रकृतिजनिता अस्ति, यथा भवितव्यं तथैव भवति, तत्र परिवर्तनं न दृश्यते। अत्र बहुवर्षणं भवति, आकंठं जलमग्नः दृश्यते कुक्कुरः, तथापि तस्य भोजनग्रहणे परिवर्तनं न लक्ष्यते। यद्वा यथा भोजनं प्राप्यते तथैव यथा स विना जलं खादति स्म तथैव खादति, तस्य भोजनग्रहणे परिवर्तनं न दृश्यते। आकंठ जलमग्नोपि स्वा लीहति, स्वा लीहति एव जिह्वया, जिह्वया लेहनं करोति, जिह्वया जिह्वया लेहनं कृत्वा भोजनग्रहणं कुक्कुरस्य एव स्वभावः वर्तते। कुक्कुरः तथैव यथा पूर्वं करोति स्म तथैव दुर्दिने अपि करोति। यदा कुक्कुरस्य कृते दुर्दिनं समायाति तस्मिन् दुर्दिने अपि तस्य भोजनग्रहणे परिवर्तनं न दृश्यते। जीवनं विपदापन्नं भवति, परितः जलं कण्ठपर्यन्तं जलं परिव्याप्तम् अस्ति, चिन्ता नास्ति, यथा भोजनं कर्तव्यं तथैव भोजनं करोति। कुक्कुरः एकः दृष्टान्तः अस्ति, दृष्टान्ते तस्य परिवर्तनं नास्ति। अयं दृष्टान्तः शिक्षयति यत् यापि वस्तु भवतु, यादृशी स्थितिर्भवतु, वयम् अस्माकं स्वभावं स्थित्यनुसारं परिवर्तनं न एव करणीयम्। स्थितिः यथा भवति, अस्माकं स्वभावः तथैव परिवर्तनं भवेत् एव न। अस्माकं स्वभावः यथा वर्तते तथैव भवितव्यम्। अर्थात् सुदिने यथा चलति दुर्दिने अपि तथैव चलितव्यम्। कण्ठपर्यन्तं जलं मग्नम् अस्ति, भयः वर्तते कुक्कुरस्य कृते, परन्तु कुक्कुरः भयं न करोति, भोजनग्रहणे पूर्ववत् करोति, यथा विना जलं यथा सुस्थितौ एव
कुक्रः भोजनं गृह्णाति स्म तथैव कुस्थितौ अपि भोजनं ग्रहणं करोति। भोजनग्रहणे कुक्रस्य परिवर्तनं नास्ति। उदाहरणं सामान्यं, किन्तु सामान्य उदाहरणे पशवः स्वकीयं स्वभावं न परित्यजन्ति, कुक्रः न परित्यजति। कुक्रः एकम् उदाहरणं, कुक्रः यथा स्वकीयं स्वभावं न परित्यजति, संघर्षं करोति, तथैव अस्माभिः संघर्षः करणीयः। जीवितुं युद्धं एव करणीयम् इति कथनस्य आशयः। जीवनस्य कृते या आवश्यकता वर्तते सा आवश्यकता अस्माभिः करणीया इति, अस्माभिः कर्तव्यं न त्यक्तव्यम्। कुक्रस्य स्वभाव इव अस्माकं स्वभावः वर्तितव्यः। कुक्रः साधारणः जीवः अस्ति, परन्तु व्यवहारे तस्य परिवर्तनं नास्ति। वयम् असाधारणाः, असाधारणशक्तिः एव अस्मासु वर्तते, अतः अस्मासु भयः न स्थातव्यः। विना भयं निर्भयाः भूत्वा वयम् एव कार्यं करिष्यामः इति कथनस्य विषयः। निर्भयाः भूत्वा अस्माभिः कार्यं करणीयमिति। कार्यक्षेत्रे भयः न स्थातव्यः। भयः एव मनुष्यस्य भावं, मनुष्यस्य व्यक्तित्वं न्यूनीकरोति। अतः किमर्थं भयं? भयं परित्यज्य अस्माभिः धैर्येण आत्मबलेन कार्यं करणीयं। दुःस्थितिः भवेत्, परन्तु अस्माकं स्वभावः तदनुसारं परिवर्तितं न भवेत्। यथा अस्माकं स्वभावः प्रचलति तथैव सर्वासु स्थितिषु एव तादृशः स्वभावः चलितव्यः। कुक्रस्य उदाहरणम् अस्माकं कृते महत् उदाहरणं वर्तते। वयं कुक्कुरा इव स्वकीयस्य व्यवहारं न परित्यज्य उत्तमतया व्यवहारः करणीयं, यथा कुक्कुरः करोति। तथैव मनुष्याः ये बुद्धिमन्तः सन्ति, ज्ञानिनः सन्ति, विचारवन्तः सन्ति, गुणवन्तः सन्ति, संग्रामिणः सन्ति, सर्वप्रकारगुणैः समलङ्कृताः सन्ति, ते अपि तथैव चिन्तयित्वा स्वकीयानि कार्याणि कुर्युः इति कथनस्य आशयः। अतः बहु सम्यक्तया कथितम्। अकण्ठजलमग्नोऽपि स्वालिहत्येव जिह्वया, यथा श्वा पूर्वं लेहनं करोति स्म तथैव विपदग्रस्तस्थितौ अपि तदेव भक्ष्यति इति कथनस्य आशयः। अतः या यस्य प्रकृतिः स्वभावजनिता केनापि न त्याज्यते। अस्माकं प्रकृतिः कया शक्त्यापि निवारिता न भवेत् इति कथनस्य आशयः। नमो नमः, नमो नमः।